नमो नमः। अद्य ई-कंटेंट अध्ययन अध्यापने च कार्ये सर्वेभ्यः सुस्वागतम्। नीतिशतकं वरिष्ठोपाध्याय कक्षायां संस्कृतवाङ्मये नीतिशतकम् एकं पुस्तकम् अस्ति। महाकवि भर्तृहरि विरचितं नीतिशतकम् एकपञ्चाशत् श्लोकतः आरभ्य 100 श्लोकपर्यन्तं 50 श्लोकाः वरिष्ठोपाध्यायकक्षायां प्रचलन्ति। उपाध्यायकक्षायाम् 1 श्लोकतः आरभ्य 50 श्लोकपर्यन्तम् उपाध्यायकक्षायां श्लोकाः प्रचलन्ति। तो अद्य अहं वरिष्ठोपाध्याय कक्षायां 51 श्लोकतः 100 श्लोकपर्यन्तं तेषु 52 श्लोकं पाठयिष्यामि। तो नीतिशतकं महाकवि भर्तृहरिणा प्रणीतं, तेषां विषये उल्लिखितम् अस्ति कि धिक्तां च तं च मदनं च इमां च मां च। तो द्रुतविलम्बित छन्दस्य लक्षणम् अस्ति द्रुतविलम्बितमाहनभौ भरौ नगण भगण भगण रगण। द्रुतविलम्बितमाहनभौ भरौ एतेषाम् अत्र श्लोकः अस्ति। अकरुणत्वमकारणविग्रह परधने परयोषिति च स्पृहा सुजनबन्धुजने स्वसहिष्णुता प्रकृतिसिद्धमिदं हि दुरात्मनां प्रकृतिसिद्धमिदं हि दुरात्मनां द्रुतविलम्बितमाहनभौ भरौ द्रुतविलम्बितमाहनभौ भरौ अरुणत्वमकारणविग्रह। इदं श्लोकम् अनेन प्रकारेण सर्वे छात्राः उच्चारणं करिष्यन्ति। अस्य श्लोकस्य सर्वप्रथमः यदि परीक्षायाम् आयाति वरिष्ठोपाध्यायकक्षायां तर्हि सर्वप्रथमः पद्यांशः अकरुणत्वं डैश डैश पश्चात् अन्ते दुरात्मनां पद्यांशः अस्ति प्रथमः। तत्पश्चात् प्रसङ्गः किमस्ति इति प्रस्तुते श्लोके महाकविना दुर्जनानां स्वाभाविकानि लक्षणानि सुवर्णितानि अस्मिन् श्लोके। अर्थात् दुर्जनाः कीदृशाः सन्ति एतादृशः अत्र अस्मिन् श्लोके वर्णितः। तत्पश्चात् अन्वयः, अस्य श्लोकस्य अन्वयः कीदृशः? अकरुणत्वम् अकारणविग्रहः परधने परयोषिति च स्पृहा सुजनबन्धुजनेषु असहिष्णुता इदं हि दुरात्मनां प्रकृतिसिद्धम् अस्ति। अस्य श्लोकस्य तत्पश्चात् अन्वय पश्चात् व्याख्या कि अस्य श्लोकस्य व्याख्या कीदृशी अस्ति कि प्रथमम् अकरुणत्वं न करुणत्वम् इति अकरुणत्वम् अर्थात दयारहिता करुणारहिता अकरुणत्वम्। अकारण विग्रह न कारणं यस्य इति अकारणं विग्रह युद्धः
एतत् अद्य कलह अर्थात व्यर्थः कलह, सरल भाषया अनुवादः, सरल भाषया व्याख्या। अकारण विग्रह व्यर्थ कलह, पर धने, पर वित्ते, पर योषिति अर्थात पर स्त्री, स्पृहा अभिलाषः। एवं च सुजन बंधु जनेषु असहिष्णुता, सुजनाः बंधुजनाः च, सुजनाश्च बंधुजनाश्च तेषु सुजन बंधु जनेषु अर्थात स्वपारिवारिक एवं साधुजन परिवारेषु। असहिष्णुता करुणाहीनता, दयाहीनता। प्रकृति सिद्ध इदम ही, इदम निश्चयेन ही निश्चयेन दुरात्मनां दुष्टजनानां प्रकृति सिद्धम, प्रकृत्या सिद्धमिति प्रकृति सिद्धम अर्थात प्रकृति वर्तते, प्रकृति सिद्धम स्वभावः अस्ति। दुर्जनानाम् एतादृशः स्वभावः अस्ति कि यत् सुजन बंधुजनेषु अहिष्णुता, असहिष्णुता, करुणा रहितः वर्तन्ते। एवं च पर धने और पर योषिति, पर वित्ते, पर योषिति, पर स्त्री अभिलाषा इच्छा कुर्वन्ति दुष्टजनाः। एवं अकरुणत्वं करुणाहीनता, दया रहिता, ते जनाः दया रहिता। अकारणम, अकारण विग्रह बिना कारणेन कलह कुर्वन्ति। कोऽपि कारणं नास्ति, किमपि कारणं नास्ति, किन्तु तर्हि अपि कलह कुर्वन्ति। ते दुष्टजनाः प्रकृतिसिद्धं स्वभावेन सिद्धं एतादृशाः दुष्टजनाः भवन्ति इति। तत्पश्चात् भावार्थः, तत्पश्चात् व्याकरणम। व्याकरणम किम कि सुजन बंधुजनेषु, सुजन बंधुजनेषु, सुजनाश्च बंधुजनाश्च इति सुजन बंधुजनाः तेषु सुजन बंधुजनेषु द्वंद्व समासः अस्मिन् स्थले, अस्मिन् स्थले द्वंद्व समासः अस्ति। एवं च दुरात्मनां, दुष्टः आत्मा यस्य सः दुरात्मः, तेषां दुरात्मनां बहुव्रीहि समासः अस्ति। एवं च प्रकृतिसिद्धं, प्रकृत्या सिद्धम् इति प्रकृतिसिद्धं तृतीया तत्पुरुष समासः वर्तते अस्मिन् वाक्ये। एवं च व्याकरणम्, एतादृश प्रकारेण व्याकरणं सर्वे छात्राः लघु लघु वाक्येन व्याकरणं ज्ञानं। तत्पश्चात् छन्दः, अस्मिन् श्लोके द्रुत विलंबित छन्दः अस्ति। द्रुत विलंबित माहनभौ भरौ। तत्पश्चात् यदि कोऽपि छात्रः अलङ्कारः अपि लिखितं वर्तते तर्हि तु अर्थान्तरन्यासः अलङ्कारः अस्मिन् श्लोके अस्ति। एतादृश प्रकारेण, एतादृशेन अस्य सम्पूर्ण श्लोकस्य संस्कृतभाषया एवं च अत्र वरिष्ठोपाध्याय कक्षा वर्तते तर्हि हिंदी भाषायां किमपि लिखितं नैव वर्तते। अर्थात बोर्ड परीक्षायां संस्कृतेन संस्कृतं भाषा लिखिता। एवं च अत्र अस्मिन् पद्यांश अस्य श्लोकस्य हिंदी भाषायां किम् अर्थः अस्ति अहं वदामि। अकरुणत्वम्, अकरुणत्वम् अकारण विग्रह अर्थात दुष्ट जन कैसे होते हैं इस श्लोक में बताया गया है कि उनकी प्रकृति कैसी होती है दुष्टों की, कि करुणा रहित, बिना कारण के कलह करना, पर धन
माने दूसरे का धन और दूसरे की स्त्री को चाहते हैं। सुजन बंधु जनेषु असहिष्णुता, अपने बंधु परिवार और जो साधु परिवार हैं, सज्जन परिवार हैं, उनसे विग्रह अर्थात उनसे द्रोह करते हैं, ईर्ष्या करते हैं, उनसे करुणा नहीं करते। ऐसे दुरात्मना माने दुष्ट जनों की प्रकृति ये सिद्ध बताई गई, ऐसी ही प्रकृति दुष्टों की कही गई है। तो आज इस श्लोक में अद्य अस्मिन् श्लोके अस्य श्लोकस्य संपूर्ण प्रसंग सप्रसंग व्याख्या वर्तते इति अलम्।